सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदगुं सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति। एतावानस्य महिमा अतो ज्यायागिश्च पूरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि। त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येहाभवात् पुनः। ततो विश्वम् व्यक्रामत् शासनानशने अभि। तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत। पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत। वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्भविः। सप्तास्यासन् परिधयः त्रिः समिधः कृताः। देवा यद्यज्ञम् तन्वानाः अबध्नन् पुरुषम् पशुम्। तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः। तेन देवा अयजन्त साध्या ऋषयश्च ये। तस्माद्यज्ञात् सर्वहुतः सम्भृतम् पृषदाज्यम्। पशुकृस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये। तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे। छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत। तस्मादश्वा अजायन्त एके चोभयादतः। गावो ह जज्ञिरे तस्मात् तस्माज्जाता अजावयः। यत्पुरुषम् व्यदधुः कतिधा व्यकल्पयन्। मुखम् किमस्य कौ बाहू काभूरोपादावुच्येते। ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः। ऊरो तदस्य यद्वैश्यः पद्भ्यागुम् शूद्रो अजायत। चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत। मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत। पद्भ्याम् भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन्। वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे। सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते। धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः। तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्। ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः। अद्भ्यः सम्भूतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण। सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान्नित्यम् विश्वम् नारायणगुं हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वम् नारायणः परः नारायणपरो ध्याता ध्यानम् नारायणः परः यच्च किञ्चिज्जगत्सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुं समुद्रेन्दम् विश्वशम्भुवम् पद्मकोशप्रतीकाशकम् हृदयम् चाप्यधोमुखम् अधो निष्ट्यावितस्याम् तेनाभ्यामुपरितिष्ठति ज्वालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततगुं शिलाभिस्तुलम्बत्याकोशसन्निभम् तस्याम् ते सुशिरगुं सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चर्विश्वतोमुखः सोऽग्रभुग्विभजम् तिष्ठन्नाहारमजरः कविः तिर्यगोध्वमदशायीरश्मयस्तस्य सन्तता सन्तापयति स्वम् देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थाद्विद्युल्लेखेव भास्वरा नीवारशोकवत्तन्वी पीताभावत्यणूपमा तस्याशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट्।